ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे श्रीलक्ष्मीवल्लभारम्भां विघ्नोमुनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् ॐ भूः ॐ भवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यों तत्सवितुर्वरेण्यं भर्गोदेवस्य धीमहि धियो जनः प्रचोदयात् ॐ आपो ज्योतिरसमृतं ब्रह्मभूर्भुवस्सवरो शुभाभ्यां शुभे शोभनाभ्युदये मुहूर्ते श्रीमहाविष्णुराज्ञया प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीवेङ्कटाचलस्य उत्तरदिग्भागे श्रीहोबिलगरुडाचलस्य पूर्वदिग्भागे श्रीरङ्गास्योत्तरदेशे कृष्णाकावेर्योर्मध्यदेशे भगवदालये भगवद्भागवताचार्यचरणसन्निधौ अस्मिन् वर्तमानेन व्यावहारिकचान्द्रमानेन प्रभवादिषष्ठरं मध्ये स्वस्ति श्रीविश्वावसुनामसंवत्सरे दक्षिणाजने हिमवन्तर्तौ पौष्यमासे शुक्लपक्षे प्रतिपत्तिथौ वासरः वासरस्तु स्थिरवासरयुक्तायां शुभनक्षत्रशुभजगशुभकरणेवगुणविशेषणविशिष्टायां स्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीः पुरुषोत्तमस्य एतदो श्रीगिरिक्षेत्रवासिनः श्रीभुनिलासमेत श्री श्रीनिवासस्वामिनः प्रीत्यर्थमश्रीमानहिनमानस्यात्रे सुगोत्रोद्भवस्य झान्सीराणीनाम्न्याः सहकुटुम्बस्यात्रे सुगोत्रोद्भवस्य वेङ्कटसुशीलादेवीनाम्न्याः सहकुटुम्बस्यात्रे सुगोत्रोद्भवस्य लक्ष्मीकुमारीनाम्न्याः सहकुटुम्बस्य गौतमसुगोत्रोद्भवस्य वेङ्कटरामकृष्णरावनामधेयस्य धर्मपत्नी इन्द्रादेवीनाम्न्याः सहकुटुम्बस्यात्रे सुगोत्रोद्भवस्य वेङ्कटेश्वररावनामधेयस्य सहकुटुम्बस्यात्रे सुगोत्रोद्भवस्य श्रीनिवासचरणराजीवनामधेयस्य धर्मपत्नी श्रीलतानाम्न्याः सहकुटुम्बस्यात्रे सुगोत्रोद्भवस्य जयशङ्करशर्मानामधेयस्य धर्मपत्नी कमलादेवीनाम्न्याः सहकुटुम्बस्य आत्रे सुगोत्रोद्भवस्य फणिकुमारशर्मनामधेयस्य धर्मपत्नी मधुशालिनीनाम्न्याः सहकुटुम्बस्य आत्रे सुगोत्रोद्भवस्य राजलक्ष्मीनाम्न्याः सहकुटुम्बस्य आत्रे सुगोत्रोद्भवस्य कुमारात्रेयनामधेयस्य धर्मपत्नी सुब्बहिमबिन्दुनाम्न्याः सहकुटुम्बस्य पराशरगोत्रोद्भवस्य कृष्णकिशोरनामधेयस्य धर्मपत्नी रम्यप्रणीतानाम्न्याः सहकुटुम्बस्य भारद्वाजसुगोत्रोद्भवस्य श्रीकरनामधेयस्य धर्मपत्नी मानसानाम्न्याः सहकुटुम्बस्य भारद्वाजसुगोत्रोद्भवस्य श्रीरामनामधेयस्य धर्मपत्नी अनुराधानाम्न्याः सहकुटुम्बस्य काश्यपसुगोत्रोद्भवस्य मायालक्ष्मीनाम्न्याः सहकुटुम्बस्य काश्यपसुगोत्रोद्भवस्य शिवप्रसादनामधेयस्य धर्मपत्नी श्रीवल्लीनाम्न्याः सहकुटुम्बस्य अय्यवार्लगोत्रोद्भवस्य वेङ्कटरमेशनामधेयस्य धर्मपत्नी श्रीदेवीनाम्न्याः सहकुटुम्बस्य वसिष्ठगोत्रोद्भवस्य शरच्चन्द्रनामधेयस्य धर्मपत्नी निहितानाम्न्याः सहकुटुम्बस्य वल्लट्लगोत्रोद्भवस्य चन्द्रशेखरनामधेयस्य धर्मपत्नी सुब्रह्मण्येश्वरीनाम्न्याः सहकुटुम्बस्य कुलकुलगोत्रोद्भवस्य पट्टाभिनामधेयस्य धर्मपत्नी पद्मानाम्न्याः सहकुटुम्बस्य विष्णुगोत्रोद्भवस्य अरुणप्रकाशनामधेयस्य धर्मपत्नी सुनीतानाम्न्याः सहकुटुम्बस्य पुष्पालगोत्रोद्भवस्य आदिशिववरप्रसादनामधेयस्य धर्मपत्नी सत्यवाणीनाम्न्याः सहकुटुम्बस्य नवनन्दलगोत्रोद्भवस्य अञ्जनाप्रियानाम्न्याः सहकुटुम्बस्य विष्णुगोत्रोद्भवस्य ललितम्मानाम्न्याः सहकुटुम्बस्य पुष्पनीलगोत्रोद्भवस्य मालकोण्डय्यनामधेयस्य धर्मपत्नी अंजम्मानाम्न्याः सहकुटुम्बस्य पमिडिपल्लगोत्रोद्भवस्य निरञ्जनकुमारनामधेयस्य धर्मपत्नी वेङ्कटदुर्गानाम्न्याः सहकुटुम्बस्य पुनकशलगोत्रोद्भवस्य उषाराणीनाम्न्याः सहकुटुम्बस्य सिरिशैलगोत्रोद्भवस्य शारदानाम्न्याः सहकुटुम्बस्य सबान्धवस्य सपरिवारस्य क्षेमस्थैर्यधैर्यवीर्यविजयाभयायुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं मेत्रो श्रीगिरिक्षेत्रवासिनः श्रीभुनिलासमेर श्री श्रीनिवासस्वामिनः ऋजुपादारविन्दे गोक्षेत्रे गोपूजां करिष्ये।